संस्कृतभारत्याः आरम्भदिनानां कार्यक्रमेषु अन्यतमः कार्यक्रमः साप्ताहिकमेलनम् इति। साप्ताहिकमेलनम् इति पदमेव यथा वदति तथा सप्ताहे एकवारं संस्कृतज्ञानां मेलनं, संस्कृत अनुरागिणां मेलनम् इति। तत्र सप्ताहे निश्चिते दिने निश्चिते समये निश्चिते स्थाने सर्वे एकत्र आगच्छन्ति, प्रतिसप्ताहम् एकत्र आगच्छन्ति, घण्टां यावत् तत्र संस्कृतेन व्यवहारं कुर्वन्तः कमपि कार्यक्रमं सञ्चालयन्ति इति मूलतः तावदेव। तत्र एकघण्टां यावत् संस्कृतेन सर्वविधं कार्यं कुर्वन्ति, संस्कृतेन एकघण्टां यावत् सर्वविध कार्यक्रमं सम्पादयन्ति इति मूलतत्त्वं। तर्हि एकघण्टां यावत् किं कुर्वन्ति? गीतं गायन्ति, काश्चन भाषा क्रीडाः क्रीडन्ति, किञ्चित् कमपि एकं विषयं स्वीकृत्य चर्चां कुर्वन्ति, विषयं कदाचित् पूर्वसप्ताहे एव निश्चिन्वन्ति, आगामि सप्ताहे तत्र अमुकविषये वयं चर्चां कुर्मः इति। नो चेत् तत्र आगत्य कश्चन एकः सूचयति इदानीम् अमुकविषये चर्चा भवतु इति। तस्यां चर्चायां ये संस्कृतेन वक्तुं शक्नुवन्ति ते संस्कृतेन वदन्ति, अन्ये किञ्चित् किञ्चित् प्रयत्नं कुर्वन्ति, इतरे शृण्वन्ति संस्कृतम्, एवं कञ्चित् कालं यावत् चर्चां कुर्वन्ति। पुनः कदाचित् कञ्चित् कालं यावत् एकं पुस्तकं, संस्कृतपुस्तकं स्वीकृत्य कश्चन एकः तत् पुस्तकं पठित्वा श्रावयति, अन्ये सर्वे शृण्वन्ति, मध्ये पदानां वाक्यानाम् अर्थः न ज्ञातः चेत् पृच्छन्ति, अथवा तस्य विवरणं कुर्वन्ति, अथवा तदुपरि चर्चां कुर्वन्ति, अथवा भाषाभ्यासस्य सम्बन्धे किमपि पुस्तकं स्वीकृत्य दशनिमेषान् यावत् तत्र पुस्तकाधारेण पाठनं भवति, अथवा प्रतिसप्ताहं किञ्चित् व्याकरणविशेष बिन्दुं स्वीकृत्य तस्य पाठनं कुर्वन्ति, किञ्चित् व्याकरणं पाठयन्ति, अथवा प्रतिसप्ताहं एकं सुभाषितं पाठयन्ति, सुभाषितस्य पाठनसमये संस्कृतेन पाठयति, अथवा एकं श्लोकं स्वीकृत्य आकाङ्क्षापद्धत्या तस्य पाठनं वा चर्चा वा चिन्तनं वा भवति। एवं प्रकारेण आहत्य एकघण्टां यावत् तत्र संस्कृतेन विविध कार्यक्रमाः भवन्ति। क्वचित् किञ्चित् शारीरिकक्रीडाः अपि क्रीडन्ति, परन्तु संस्कृतेन। एवं घण्टां यावत् संस्कृतेन विविध व्यवहारं, शिक्षणं, पाठनं, पठनं, हसनं, विनोदकणिकां वदन्ति, बहवः उपायाः सन्ति, कथाः वदन्ति, कथायाः पुनः चर्चां कुर्वन्ति। आहत्य एकघण्टां यावत् संस्कृते एतादृशं वैविध्यपूर्णकार्यक्रमं कुर्वन्ति इति कारणतः घण्टा यावत् तत्र बहु उत्साहः अपि भवति, घण्टा कथम् अतीता इत्यपि ज्ञानं न भवति, अपि च घण्टां यावत् तत्र संस्कृत अभ्यासः अपि भवति, अथवा संस्कृतविषये चर्चां स्वीकुर्वन्ति, संस्कृतप्रचारः कथं करणीयः, किं कार्यं करणीयम्, अस्माभिः किं करणीयम्, अस्माकं लक्ष्यं किं भवेत्, वर्षे किं किं करणीयम्, एवं कार्यविषये अपि तत्र चर्चा भवति। एवम् आहत्य एतेन एवं प्रतिसप्ताहं नियतरूपेण तत्र मेलनेन, नियतरूपेण चिन्तनेन तेषाम् उत्साहः अधिकः भवति, प्रेरणा अधिका भवति, भाषा परिशुद्धा भवति, भाषाज्ञानम् अधिकं भवति। एवं कालक्रमशः तत्र तेषां सङ्घटनम् अपि वर्धते, तत्र कार्ययोजनाम् अपि कुर्वन्ति। एवं साप्ताहिकमेलनद्वारा तत्र संस्कृतभारत्याः कार्यवर्धनम् आरम्भदिनेषु यत् अभवत्, तत्र संस्कृतभारत्याः कार्यवर्धने साप्ताहिकमेलनस्य योगदानम् अद्भुतम्, महत् आसीत्। तथैव तर्हि तत् साप्ताहिकमेलनम् अस्माभिः पुनरपि आरब्धव्यानि, तत्र नाम इदानीं प्रचलन्ति, तद् अस्माकं स्थाने तत्र व्यवस्थितरूपेण नियतरूपेण सञ्चालनीयं। वस्तुतः आरम्भदिनेषु अस्माकं सर्वेपि प्रमुखकार्यकर्तारः, महान्तः विद्वांसः, पण्डिताः, ते अपि साप्ताहिकमेलनेषु संस्कृतछात्रैः सह छात्राः इव अत्यन्त समरसः भूत्वा भागं वहन्ति स्म। तेन किम् अभवत्? विद्वांसः अपि सन्ति, सामान्यजनाः अपि सन्ति, सर्वे मिलित्वा संस्कृतेन व्यवहरन्ति, संस्कृतेन क्रीडन्ति। तस्य परिणामः असदृशः, महान्। तत्र सर्वेषामपि बहु प्रेरणा अपि भवति तेन। एवं परन्तु आरम्भदिनेषु साप्ताहिकमेलनानि एकवर्षं न,
त्रीणि वर्षाणि 5 वर्षाणि 8 वर्षाणि 10 वर्षाणि निरन्तरम् अविच्छिन्नरूपेण साप्ताहिकमेलनानि प्राचलन् इति उदाहरणानि सन्ति बहुषु नगरेषु। एवम् इदानीमपि मम निवेदनं संस्कृतभारत्याः कार्यकर्तारः यत्र यत्र सन्ति तत्र एतादृशानि साप्ताहिकमेलनानि चालयेयुः, निरन्तरं चालयेयुः, नियतं चालयेयुः, अविरतरूपेण चालयेयुः। क्वचित् एवमपि उदाहरणानि सन्ति यत् कदाचित् 2-3 मासानि यावत् केनचित् कारणेन वृष्टिकारणेन वा वृष्टिकालकारणेन अथवा परीक्षाकारणेन कदाचित् संख्या न्यूना भवति। सत्यं संख्या न्यूना भवति चेत् सहजतया जनानाम् उत्साहः अपि न्यूनः भवति, अपि च तदा निरुत्साहः भवति। तादृशेषु सन्दर्भेषु अपि केषुचित् स्थानेषु कश्चन एकः अस्ति चेदपि सः एकः तत्र निश्चितस्थानं गत्वा 1 घण्टां यावत् तत्र उपविश्य साप्ताहिक यदि बहुजनाः भविष्यन् चेत् किं किम् अकरिष्यन् तत्सर्वं करोति। एकः एवं यदा दृढतया तिष्ठति, आधाररूपेण तिष्ठति, अखण्डतया मेलनं सञ्चालयति, तदा क्रमशः अन्येपि आगत्य पुनः सम्मिलिताः भवन्ति, पुनः साप्ताहिकमेलनं पुनः उज्जीवितं भवति, पुनः अग्रे यथावत् अनुवर्तते। एवम् अपि च वस्तुतः अतः तस्य साप्ताहिकमेलनस्य ये भागभागिनः सदस्याः वा अथवा प्रतिभागिनः स्युः ते सर्वैः अपि तेषु एकैकेनापि मनसि स्थापनीयं समयः अस्ति वा नास्ति वा इति प्रश्नः न, समयः अस्ति चेत् गच्छामि इति चिन्तनं न, समयं कल्पयित्वा गच्छामि इति चिन्तनं करणीयम्, अपि च अन्यकार्याणि पार्श्वे स्थापयित्वा गन्तव्यम् इति चिन्तनीयम्, अपि च अन्यत्र कदाचित् गमनं न भवेत्, अन्यकार्यं न भवेत्, परन्तु संस्कृत साप्ताहिकमेलनं त्यक्तं न भवेत् इति आग्रहपूर्वकं तत्र गन्तव्यं। स्वनिमित्तं केवलं न, इतरेषां निमित्तमपि गन्तव्यम्। अहं गच्छामि चेदेव इतरेषां प्रेरणा अधिका भवति, यदि अहं न गच्छामि तर्हि इतरेषां प्रेरणा ह्रासः भवति, उत्साहभङ्गः भवति, अतः अपि मया गन्तव्यम्। इतरेषां निमित्तमपि मया गन्तव्यं, संस्कृतभारत्याः निमित्तं मया गन्तव्यं, संस्कृतकार्यार्थं मया गन्तव्यं, संस्कृतार्थं गन्तव्यं। सप्ताहे 1 घण्टा संस्कृताय दत्ता अस्ति, तत् पुनः मया न प्रतिस्वीकरणीयम्, अतः अवश्यमेव साप्ताहिकमेलनं गन्तव्यम् इति सर्वेणापि कार्यकर्त्रा संस्कृतानुरागिणा चिन्तनीयं। संस्कृतकार्यस्य आधारभूतविषयः एषः। अतः एवं साप्ताहिकमेलने सर्वे अपि वयं भागं वहेम, तत्र उत्साहेन चर्चायां भागं वहेम। साप्ताहिकमेलनानि यावन्ति अधिकानि भवन्ति तावत् संस्कृतकार्यस्य कार्यकर्तॄणां निर्माणं भवति। वस्तुतः शरीरे यथा नूतनकोश उत्पादनस्य स्थानम् एक व्यवस्था अस्ति, तथा साप्ताहिकमेलनमपि तथैव। सम्भाषणशिबिराणाम् अनन्तरमपि ये निरन्तरं साप्ताहिकमेलनम् आगच्छन्ति तेषां भाषा शुद्धा भवति, पुनः भाषा परिष्कारः भवति, भाषा ज्ञानमपि वर्धते। वस्तुतः अनुवर्ति शिक्षणरूपेणापि साप्ताहिकमेलनस्य प्रयोगः भवति। वस्तुतः साप्ताहिकवर्गः इति अपरः कश्चन कार्यक्रमः अस्ति, तस्य स्वरूपं साप्ताहिकमेलनसदृशमेव। साप्ताहिकमेलनं भिन्नं, साप्ताहिकवर्गः भिन्नः। साप्ताहिकमेलनं तावत् तत्र भाषा शिक्षण मात्रं न, तत्र विनोदः, आनन्दः, कार्यचिन्तनं, संस्कृत व्यवहार यथा अन्यत्र समाजे अन्यत्र संस्कृत व्यवहारस्य एवम् अवसराः स्वयं कल्पिताः स्वयं निर्मिताः भवेयुः, परन्तु बहुजनाः अहम् अन्यैः सह संस्कृतेन वक्तुं शक्नुयाम् अथवा अन्यद्वित्राः लभ्येरन्, अहं सर्वत्र संस्कृतेन वदेयं, सः भिन्नः विषयः। परन्तु 10 जनाः एकत्र निरन्तरं संस्कृतेन वदेयुः इति स्थितिः समाजे यदि अन्यत्र नास्ति, अत्र साप्ताहिकमेलनं तादृशं किञ्चन स्थानम्। अतः तद् अस्माकं यथा मन्दिरं यथा गच्छामः तथा साप्ताहिकमेलनगमनं नाम मन्दिरगमनं। वाग्देव्याः पूजार्थं, शारदायाः पूजार्थं तत्र गम्यते इति तावत्या श्रद्धया अस्माभिः साप्ताहिकमेलनं गन्तव्यं। साप्ताहिकमेलनं अस्माकं प्राणभूतम् इव अस्माभिः चिन्तनीयम्।